नवे नमः। नमस्सभाभ्यः सभापतिभ्यश्च। पुराणेषु वा इति पुराणेषु एवञ्च कवयः उक्त तेषाम् अनुसारेण च तैः उक्त वृक्षविज्ञानम् अधिकृत्य किञ्चिदत्र प्रस्तौतुम् इच्छामि। अस्माकं सुखमयजीवनाय प्रकृतिः बहुधा उपकरोति। पृथिव्यप्तेजो पृथिवी अप् तेजः वायु आकाशरूप पंचभूतात्मिका प्रकृतिः एव मानवशरीरनिर्माणे भागं वहति। न केवलं मानवानां किन्तु 84,00,000 प्रकृतिरेव उपकारिणी इति वक्तुं शक्यते। विना प्रकृतिः अस्माकं जीवनमेव नास्ति इति। अतः प्रकृत्यां विद्यमानानां वृक्ष पशुपक्ष्यादीनां जीवनादेव अस्माकं जीवनं सुखमयं भवति इति मत्वा स्वपरिसरे विद्यमानानां पशुपक्ष्यादीनां सुखाय मानवेन प्रयत्नः कर्तव्यः इति। एवञ्च अनेन रक्षणेन किं फलम् अवाप्स्यते इत्यत्र उच्यते। अस्माभिः सर्वैः ज्ञायन्ते एव गोरक्षणेन गावः अस्मभ्यः पीयूषरूपक्षीरं लभ्यते। एवञ्च गोसम्बन्धितद्रव्याणि आयुर्वेदे च उपयुज्यन्ते। अन्येषां केषाञ्चन पश्वादीनां रक्षणेन तैः कीटकानि इत्यादृशानि हरन्त्येव। एवञ्च ततः वृक्षरक्षणेन किं लभ्यते अस्माभिः इति अत्र किञ्चित् प्रस्तौमि। वृक्षाणां त्वचादयः कर्गजनिर्माणे अर्थात् पेपर् निर्माणे उपकुर्वन्ति। एवञ्च फलानि अस्माकम् उदरपूर्णार्थं ददन्ति। पुष्पाणि अलङ्कारपोषकाणि भवन्ति। पत्राण्यपि औषधनिर्माणे उपकुर्वन्ति। शरीरमपि अर्थात् वृक्षस्य शरीरमपि गृहनिर्माणे उपयोगितुं शक्यते। अतः उच्यन्ते दशकूपसमावापि दशवापि समः हृदः दशहृदसमो पुत्रः दशपुत्रसमो द्रुमः इति इत्यादि उद्घोषणम् अस्माभिः श्रूयते एव। वृक्षाणामपि सुखदुःखादि विकाराः सन्त्येव इति अस्माकं पूर्वजानाम् अनुभवैकवेद्यः विषयः। वृक्षेष्वपि जीवः विद्यते इति। एवञ्च तेषां निःश्वासादिद्वारा एव प्राणवायुः उत्पद्यते इति च जानन्त्येव। वृक्षाणां पोषणरक्षणद्वारा वातावरणे समतौल्यं साधयितुं शक्नुमः। वायुप्रसारार्थं वर्षादिपतनार्थं च वृक्षाणाम् आवश्यकता अधिकं वरीवर्ति। अस्मभ्यं केवलं जलमात्रं स्वीकृत्य मधुराणि फलानि यच्छन्ति वृक्षाः। वृक्षाः देवतास्वरूपाः एव इति मत्वा गृहेषु तान् सुतनिर्विशेषं पोषयेयुः इति वनदेवताः इति मानवीकरणं कृत्वा तान् सम्बोधयन्ति। वृक्षादीनां पूजां कुर्युः। वृक्षाणां रक्षणद्वारा अस्माकम् आरोग्यमपि वर्धते। अतः परस्परं वर्धयन्तः श्रेयः परमवाप्स्यथ इति वक्तुं शक्यते। एवञ्च वृक्षो रक्षति रक्षितः इति संस्कृतभाषायाम् एवञ्च आङ्ग्लभाषायाम् ईच् वन् प्लाण्ट् वन् इत्यादि उद्घोषणानि समाजे तदर्थमेव प्रविष्टानि। अत एव वृक्षाणां पोषणविषये महर्षयः कवयश्च स्वीयग्रन्थेषु बहुधा प्रतिपादनम् अकुर्वन्। सन्निहितदेवतास्तपोवनतरवः इति कालिदासेन शकुन्तला कथं वृक्षपोषणं करोति इति वर्णितम्। अतः इदानीं वृक्षाणां रोपणविषये के नियमाः, कथं जलसेचनं कर्तव्यम्, एवञ्च गृहाणां परितः के वृक्षाः रोपणीयाः इत्यादि विषयाः प्रस्तूयन्ते। अत्र आदौ
वृक्षरोपणविधिः वृक्षं कथं रोपणीयम् इति विषयं वृक्षारोपणविधिः वृक्षाः कथं रोपणीयाः इत्यादि इति विषयम् आदौ प्रस्तूयते। गृहस्य परितः वृक्षारोपणात् पूर्वं तेषाम् आवश्यकजलार्थं पुष्करिणी निर्मेतव्या। नदीपरिवाहात् पुष्करिणीपर्यन्तं कुल्यादिकं निर्मेतव्यं। ततः वरुणं विष्णुं पर्जन्यञ्च सम्पूज्य हस्त मख अनुराध पुष्यमि ज्येष्ठ उत्तरफल्गुनी उत्तराषाढ़ उत्तरप्रोष्ठपद इत्यादि नक्षत्रेषु जलाशयारम्भः करणीयः। अनन्तरम् उत्तरातृतीयं स्वाति हस्त रोहिणी श्रवण मूल इत्येतेषु नक्षत्रेषु चन्द्रं ब्रह्माणं च सम्पूज्य वृक्षारोपणं करणीयं। ततः वृक्षस्य अन्यद्वृक्षस्य मध्ये అంటే वृक्षयोर्मध्ये 20 हस्त भूभागः त्यक्तव्यः। अयम् उत्तमपक्षः भवति। एवञ्च 16 हस्तदूरं मध्यमं 12 हस्तदूरम् अधमपक्षेण दृश्यते। एतस्य अन्तरस्य मध्ये वृक्षः रोहति चेत् अस्त्रेण सह वृक्षः शोधयितव्यः, नो चेत् सः विफलः भविष्यति इति च उच्यते। ततः वृक्षस्य जलसेचनविधि अरिष्ट अशोक पुन्नाग श्रीश प्रियंगु कदली जम्बु वकुल दाडिमी इत्येतेषां वृक्षाणां ग्रीष्म ऋतौ प्रातः सायं जलसेचनं करणीयं। शीतकाले सायं समये जलसेचनं करणीयं। वर्ष ऋतौ तु भूमिः शुष्का भवति चेत् रात्रिसमये जलसेचनं कर्तव्यम्। एवञ्च ततः वृक्षदोहदप्रक्रियाः कथं वृक्षाः रक्षणीयाः इति विषयं प्रस्तूयते। घृतपङ्कमिश्रितं शीतलजलेन सेचनं करणीयं। वृक्षाणां फलनाशनं सम्भवति चेत् कुळुत्थ माष मुद्ग यव तिलैः घृतञ्च मेलयित्वा शीतलजलेन सेचनं करणीयं। तदा ते वृक्षाः सर्वदा फलप्रदाः भविष्यन्ति। अजानां मेषाणां मलं यवचूर्णं तिलांश्च मेलयित्वा सप्तरात्रं निधाय अनन्तरं वृक्षाणां सेचनं कर्तव्यं। तदा फलपुष्पवृद्धिः सञ्जायते। मत्स्ययुतजलाशयात् जलं समानीय सेचनं कृतश्चेत् वृक्षः वृद्धिः भविष्यति। एवञ्च आम्रवृक्षाणां मत्स्यमिश्रितं शीतलजलम् अत्यन्त उपयुक्तं भविष्यति। खर्जूर नालिकेर वृक्षौ लवणजलम् अत्यन्तम् उपयोगाय भवति इति च उक्त्वा गृहस्य परितः के वृक्षाः रोपणीयाः इति उच्यते। गृहस्य उत्तरभागे प्लक्षवृक्षः, प्राच्यां दिशि वटवृक्षः, दक्षिणभागे आम्रवृक्षः, प्रतीच्यां दिशि अश्वत्थवृक्षाश्च रोपणीयाः। एवञ्च उद्यानवनं निर्मेतव्यं। गृहसमीपे पुष्पिततिलवृक्षाः गृहपरितः शोभाकारकाः भवन्ति इति। एवञ्च गृहस्य वामभागे उद्यानवनं निर्मेतव्यम् इति च उक्त्वा ततः वृक्षारोपणे फलानि कानि इति उच्यन्ते। वृक्षारोपणात् वातावरणकालुष्यं नश्यति। वातावरणे समतौल्यत्वं भवति। गृहस्य शोभा आयाति। अस्माकम् उपयोगाय भवति इत्यादीनि सन्त्येव। वृक्षारोपणात् अन्यान्यपि फलानि भविष्यन्ति इति उच्यन्ते। तानि अश्वत्थवृक्षारोपणेन यावत् फलम् आयाति तावत् पुत्रसहस्रेणापि नायाति इति अग्निपुराणे दृश्यते। एवञ्च अश्वत्थवृक्षपोषणेन सः धनवान् भवति इति। ततः अशोकस्य वृक्षपोषणेन
शोकं नाशयति इति प्लक्षवृक्षेण यज्ञप्रदः भवति एवञ्च क्षीरवृक्षेण एवं क्षीरवृक्षेणापि विशेषफलम् अवाप्स्यते। ततः जम्बूवृक्षारोपणात् स्त्रीसन्ततिः भविष्यति इति एवञ्च उत्तमभार्या अपि भविष्यति इति दाडिमवृक्षारोपणेन पुण्यफलं प्राप्नोति। पलाशवृक्षारोपणेन वेदसम्बन्धं ज्ञानम् अवाप्स्यते। अतः एव उपनयनकाले ब्रह्मचारिणः तेषां हस्ते पलाशदण्डं समायान्ति। श्रीवृक्षः शङ्करप्रीतिकरः एवञ्च अतः एव शिवालयेषु श्रीवृक्षान् रोपयन्ति। ततः चन्दनः चम्पकवृक्षः सौभाग्यप्रदः, वकुलः कुलवर्धकः इति केतकी शत्रुनाशिनी, केतकी वृक्षः शत्रुनाशकरः, नारिकेलः नारिकेलः बहुभार्यां यच्छन्ति इति एवञ्च शत्रुभयञ्च नाशयति इति अन्यानि फलान्यपि दृश्यन्ते एव। अत्र एतावत्पर्यन्तम् उक्त्वा एतादृशम् अवकाशं दत्तवद्भ्यः महद्भ्यः सर्वेभ्यः पुनः धन्यवादान् व्याहृत्य विरमामि। इदानीं कृष्णकुमार वृक्षवैशिष्ट्यं वैज्ञानिकविशेषाः इति उक्तवन्तः। तत्र एतत्पर्यन्तम् उपन्यासं कृतवन्तः पाञ्चरात्रागमरीत्या वा पौराणिकरीत्या वा? पौराणिकरीत्या एव। पाञ्चरात्रेण अस्ति? पाञ्चरात्रेण न भवति। तत्र पौराणिकरीत्या पाञ्चरात्रे अपि विद्यते एव, परन्तु मया उक्तं पुराणान्तर्गतविषयं मया प्रस्तावितमस्ति। तत्र क्षीरवृक्षम् इति उक्तं खलु? किं नाम? क्षीरवृक्षं नाम पनसवृक्षं वा? पनसवृक्षं वा? पनसवृक्षम् अस्माकं नाम वृक्षात् क्षीरकारिणी इति उच्यते। नाम फलसहितं क्षीरमपि तस्मात् बहिः आगच्छति। पनसः अथवा अर्कवृक्षः आम्रवृक्षः इत्येताः क्षीरवृक्षाः इति। तत्र क्षीरवृक्षाः इति चेत् तत्र फलवृक्षाः इत्येव इति वक्तुं शक्यते वा? वक्तुं शक्यते एव, परन्तु फलवृक्षाः सर्वेपि क्षीरवृक्षाः नैव। ये फलवृक्षाः तत्र केचन वृक्षाः एव क्षीरवृक्षाः इति संज्ञा भवति। वृक्षा अन्येषु अपि भवति। वृक्षेभ्यः यदि क्षीरम् आयाति चेत् ते क्षीरवृक्षाः इति। तत्र जिगुरु इति वर्तते खलु, तन्नाम